ध्यायेत् काळीं महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां ललज्जिह्वां पूर्णचन्द्रनिभाननां नीलोत्पलदलप्रख्यां शत्रुसङ्गविदारिणीं वरमुण्डं तथा खङ्गं मुसलं वरदं तथा बिभ्राणां रक्तवदनां दंष्ट्राणीं घोररूपिणीम् अट्टहासनिरतां सर्वदा च दिगम्बरां शवासनस्थितां देवीं मुण्डमाला विभूषिताम् इति ध्यात्वा महादेवीं ततस्तु हृदयं पठेत्। ॐ कालिका घोररूपाध्या सर्वकामफलप्रदां सर्वदेवस्तुता देवी शत्रुनाशं करोतु मे। ह्रीं ह्रीं स्वरूपिणी श्रेष्ठा त्रिषु लोकेषु दुर्लभा तव स्नेहान्मयाख्यातं न देयं यस्य कस्यचित् अथ ध्यानं प्रवक्ष्यामि निशामय परात्मिके यस्य विज्ञानमात्रेण जीवन्मुक्तो भविष्यति नागयज्ञोपवीतां च चन्द्रार्धकृतशेखरां जटाजूटां च सञ्चिन्त्य महाकालसमीपगाम् एवं या साधयः सर्वै ये प्रकुर्वन्ति मानवां प्राप्नुवन्ति च ते मोक्षं सत्यं सत्यं वरानने। यन्त्रं शृणु परं देव्या सर्वाभीष्टप्रदायकं गोप्यात् गोप्यतरं गोप्यं गोप्यात् गोप्यतरं महत् त्रिकोणं पञ्चकं चाष्टकमलं भूपुरान्वितं मुण्डपङ्कितं च ज्वालां च काळियन्त्रं सुसिद्धितं मन्त्रं तु पूर्वं कथितं धारयस्व सदात्म्ये देव्या दक्षिणकाळयास्तु नाममालां निशामय काली दक्षिणकाली च कृष्णरूपा परात्मिका मुण्डमाली विशालाक्षी सृष्टिं संहारकारिणी स्थितिरूपा महामाया योगनिद्रा भगात्मिका भगसर्पिपालरता भगध्येया भगङ्गजा आद्या सदा नवाघोरा महातेजा कराळिका प्रेतवाहा सिद्धिलक्ष्मीरनिरुद्धा सरस्वती नामान्येतानि सुभगे ये पठन्ति दिने दिने तेषां दासस्य दासोऽहं सत्यं सत्यं महेश्वरी। ॐ कालीं कालहरां देवीं कङ्काळीं बीजरूपिणीं कालरूपां कलातीतां कालिकां दक्षिणां भजे कुण्डगोलप्रियां देवीं स्वयंभूतां सुमप्रियां रतिप्रियां महारौद्रीं कालिकां प्रणमाम्यहं दूतिप्रियां महादूतीं दूतियोगेश्वरीं परां दूतो योग्भव वरदां दूतिरूपां नमाम्यहम्।